सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। त्रयोदशं दशकं सप्तमः श्लोकः। भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरं कराग्रेण स्वेन श्रवणपदमूले निरवधीः। पदच्छेदः। भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततः मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिः मुष्टिप्रहृतिभिः अभिघ्नन्तम् असुरं कराग्रेण स्वेन श्रवणपदमूले निरवधीः। अन्वयः। ततः मायाचक्रे भवच्चक्रज्योतिष्कणलवनिपातेन विधुते सति विततघनरोषान्धमनसं गरिष्ठाभिः मुष्टिप्रहृतिभिः अभिघ्नन्तम् असुरं स्वेन कराग्रेण त्वं श्रवणपदमूले निरवधीः। युद्धवर्णनमस्ति। ततः अनन्तरं मायाचक्रे, मायानां चक्रे, आसुरीणां मायानां समूहे, असुरस्य मायाप्रयोगसमूहे भवच्चक्रज्योतिष्कणलवनिपातेन विधुते सति भवतः विष्णोः सुदर्शनाख्यस्य चक्रस्य ज्योतिष्कणस्य यः लवः तस्य निपातेन भगवतः सुदर्शनचक्रस्य ज्योतिषः तेजसः कणः स्फुलिङ्गलेशस्य लवस्य प्रसरणेन मायाचक्रे विधुते सति, असुरस्य मायाचक्रे विधुते, चकिते सति, चलिते सति, त्यक्ते सति, यथा रवेः सूर्यस्य प्रकाशलेशनिपातेन नैशं तमः निशाभवं तमः तद्वत् दर्शनं गते सति विततघनरोषान्धमनसं, विततः विशेषेण ततः व्याप्तः यः घनः निबिडः रोषः कोपः तेन अन्धं मनः यस्य तं विततघनरोषान्धमनाः तं क्रोधातिरेकेण प्रनष्टविवेकम् असुरम् इति। मनसः आन्ध्ये विततघनरोषः हेतुः। कोपान्धता इति उच्यते किल। भगवतः करकलितं सुदर्शनं तस्य अनन्यसाधारणं प्रभावं च दृष्ट्वापि प्राग्जन्मनः शापप्रभावेन सनत्कुमाराणां शापेन स्वस्वामिनं वैकुण्ठमूर्तिम् अजानन्तम् इति वा अन्धमनसम् इति इत्यस्य भावः। विततघनरोषान्धमनसम् असुरं गरिष्ठाभिः मुष्टिप्रहृतिभिः अभिघ्नन्तं च असुरं। गरिष्ठाभिः अत्यर्थं गुरुभिः, गुरुतराभिः, मुष्टिप्रहृतिभिः मुष्टिप्रहारैः अभिघ्नन्तं ताडयन्तं विजिगीषया जेतुम् इच्छया पुनः पुनः प्रयुञ्जानम् असुरं हिरण्याक्षं त्वं श्रीवराहमूर्तिः स्वेन करेण स्वपादाङ्गुष्ठेन इत्यपि पाठः अस्ति। यतोहि दैत्य ऋषभः पादाहतः इति भागवते उक्तमस्ति। सोऽपि दैत्यापसदः पदाहतो मुखं प्रपश्यन् तनुमुत्ससर्ज इत्यपि भागवते अस्ति। अत्र अयं पाठोऽपि साधुरेव। वराहस्य तथा मृगाणां सामान्यतया
पूर्वपादयोरेव करत्वात् करेण अहन् इति पादाहतः इति च अविरुद्धमस्ति, विरुद्धं नास्ति। शरीर अवयवः समानः। स्वेन कराग्रेण अथवा स्वपादाङ्गुष्ठेन वा श्रवणपदमूले निरवधिः, तस्य असुरस्य कर्णमूले श्रवणपदमूले निरवधिः नितरां ताडितवान् असि इति। निरुपूर्वात् हन्तेः हन्तेः लुङ्लकारे परस्मैपदे मध्यमपुरुष एकवचनम्। भागवते वर्णितमस्ति प्रादुष्कृतानां प्रत्यक्षीभूतानाम् आसुरीणां मायानां विनाशेन त्रिपात् भगवान् दयितं प्रति असुरं प्रति सुदर्शनास्त्रं प्रायुङ्क्त इति। स्वमायासु विनष्टासु सतीषु हिरण्याक्षः कोपेन भगवतः आलिङ्गनं कृतवान्। वज्रसारैः मुष्टिभिः विनिघ्नन्तं तम् असुरम् अधोक्षजः भगवान् करेण कर्णमूले अहन्, यथा इन्द्रः वृत्रासुरमिव। तं मुष्टिभिर्विनिघ्नन्तं वज्रसारैरधोक्षजः करेण कर्णमूले अहन्, यथा त्वाष्ट्रं मरुत्पतिः इति भागवते। अथ भगवतः सुदर्शनचक्रस्य ज्योतिष्कणलव निपातेन दैत्यमायासमूहे विधुते सति क्रोधातिरेकेण प्रनष्टविवेकं वितत घनरोषान्धमनसम् अतिगुरुभिः मुष्टिप्रहारैः ताडयन्तं हिरण्याक्षं तम् असुरं भगवान् कराग्रेण तस्य श्रवणपदमूले अत्यर्थम् अताडयत् इति। भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितत घनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरं कराग्रेण स्वेन श्रवणपदमूले निरवधिः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओं। श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।